यस्य ज्ञानदया सिन्धोरगाधस्य अनघागुणाः सेव्यतामक्षयो धीराः सर्ष्ये चामृताय च। मन्यः अमरकोशः इत्याख्यस्य ग्रन्थस्य वयं तत्र चतुर्थीं कक्षां गतकक्षां कृतवन्तः। गतपाठे वयं यद्यत् पठितवन्तः तदेकवारं स्मृत्वा अग्रे गमिष्यामः। चतुर्थः पाठः गतपाठः प्रवृत्तः आसीत्। अत्र ततः अपि प्राक्तने पाठे आरब्धः श्लोकः भेदाख्यानाय न द्वन्द्वो नैकशेषो न संकरः कृतोत्तरभिन्नलिङ्गानाम् उक्तानां क्रमादृते इति अंशः तत्र अस्माभिः सोदाहरणं चर्चितः। किञ्च त्रिलिङ्ग्यां त्रिष्विति पदं नाम त्रिषु लिङ्गेषु यत् पदं भवति स्त्रीलिङ्गेऽपि पुल्लिङ्गेऽपि नपुंसकलिङ्गेऽपि तदर्थं त्रिषु इति पदं ग्रन्थकारेण प्रयुक्तम् अस्ति। पुल्लिङ्गे स्त्रीलिङ्गे च वर्तते यत् पदं तस्य कृते तु मिथुनशब्दस्य तस्य कृते तु द्वयोः इति शब्दस्य प्रयोगः कृतः अस्ति। मिथुने अर्थात् पुल्लिङ्गे स्त्रीलिङ्गे च वर्तते यः शब्दः तदर्थं निषिद्धलिङ्गं शेषार्थं यस्य शब्दस्य लिङ्गस्य निषेधः कृतः ततः अवशिष्यते यल्लिङ्गं तल्लिङ्गं तस्य शब्दस्य भवति। अपि च विशिष्टं तत्र वयमेकं विषयं दृष्टवन्तः त्वन्ताथादिन पूर्वभाग इति। तु यस्य अन्ते भवति अथ यस्य च आदौ भवति तादृशं पदं पूर्वपदेन सह सम्बन्धं न भजते इति एषः विषयः अपि विविधैः उदाहरणैः अथवा विविधानि उदाहरणानि पुरस्कृत्य अस्माभिः दृष्टः मन्यः। अधुना पञ्चमस्य पाठस्य आरम्भः भवति अस्माकं क्रमे। इदानीम् एतावता मम एषः ग्रन्थः कथम् अवगन्तव्यः भवद्भिः अध्येतृभिः इति कोशकारः तत्र प्रतिपादितवान्। अधुना साक्षात् तत्र शब्दानां कथनम् आरभते अमरसिंहः। यथा वयं जानीमः प्रथमे काण्डे प्रथमः वर्गः स्वर्गवर्गः भवति इति। अस्मिन् च वर्गे तत्र एकसप्ततिः श्लोकाः भवन्ति। स्वर्ग सम्बद्धाः ये शब्दाः भवन्ति ते शब्दाः अस्मिन् वर्गे उपात्ताः वर्तन्ते अथवा पठिताः वर्तन्ते। स्वर्गशब्दस्य पर्यायशब्दाः अपि च स्वर्गे यत् यत् भवति यथा देवाः भवन्ति तर्हि तेषां देवानामपि पर्यायशब्दाः अत्र पठिताः वर्तन्ते। क्रमशः वयम् अग्रे एतत् सविस्तरं पठिष्यामः। मया 10 श्लोकान् यावत् पारायणं कारितमासीत्। यद्यपि मया इदमपि अत्र वचनं कृतमस्ति यत् अहं वर्गशः पारायणं केवलं पारायणम् ओन्ली चैण्टिङ्ग् ऐ विल् प्रोवैड् तद् अहं निश्चयेन करिष्यामि। यावत्पर्यन्तं पादः समाप्तः भवति अथवा मध्ये कदाचित् मम समयः लभ्यते अवश्यं तत् सेत्स्यति मान्यः। प्रथमं श्लोकं वयं पश्यामः। स्वरव्ययन् स्वर्गनाक त्रिदशालयाः सुरलोकोऽद्यो दिवौ द्वे स्त्रियां क्लीबे त्रिविष्टपम् इति अस्ति। वयं प्रतिश्लोकं पदच्छेदविचारं
सामान्यतया अन्वयविचारम् अपि च श्लोकेषु विद्य विद्यमानानि यानि पदानि सन्ति तेषां पदानां व्याकरणदृष्ट्या व्युत्पत्तिम् अपि चिन्तयिष्यामः। यतोहि स्वर्गशब्दस्य एते एते शब्दाः पर्यायशब्दाः सन्ति, अथवा कस्यापि शब्दस्य एते एते पर्यायशब्दाः सन्ति। किमर्थं ते पर्यायशब्दाः सन्ति? तत्र व्युत्पत्तिगतः यः अर्थः, तस्य अर्थस्य कः सम्बन्धः, किं का समानता च भवति इति वयम् अत्र विस्तरेण विचारयिष्यामः। अस्य श्लोकस्य अहं पदच्छेदं यदि वदेयं तर्हि अत्र प्रथमं पदं भवति स्वः इति। स्वः। द्वितीयम् अव्ययं भवति, नाम स्वर्गशब्दस्य पर्यायवाचकेषु प्रथमः शब्दः अमरकारेण प्रयुक्तः, अमरकोशकारेण प्रयुक्तः स्वः इति। एषः शब्दः अथवा एतत् पदम् अव्ययं भवति। भवद्भिः अव्ययस्य विषये कदाचित् श्रुतं स्यात्। यथा च, अपि, इति, वा, यथा, तथा, इतः, ततः एतानि सर्वाणि अव्ययानि भवन्ति। महाभाष्यकारेण अव्ययस्य किञ्चन लक्षणमपि कृतमस्ति। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न व्येति तदव्ययम्। अस्य महाभाष्यकृतः अव्ययलक्षणस्य सामान्यमर्थं कथयामि चेत् तादृशं शब्दस्वरूपम् अथवा तादृशं पदस्वरूपं यस्य त्रिषु अपि लिङ्गेषु समानं रूपं भवति, त्रिषु अपि वचनेषु समानं रूपं भवति, सर्वासु विभक्तिषु तस्य समानमेव रूपं भवति, तस्य स्वरूपे परिवर्तनं न भवति। यथा उदाहरणाय भवद्भिः च इति अव्ययं श्रुतं स्यात् यदि, तर्हि सर्वदा च इति च रूपेण एव भवद्भिः श्रुतं स्यात्। तत्र चः, चौ, चाः, चं, चौ, चान्, चाभ्यां किमपि एतादृशानि रूपाणि न श्रुतानि स्युः। तादृशं शब्दस्वरूपम् अव्ययं भवति इति सामान्यतया उच्यते, प्रायशः उच्यते। क्वचित् अपवादाः अपि सन्ति, क्वचित् अव्ययानां विभक्तयः अपि भवन्ति। वचनेषु विभक्तिषु च रूपभेदः अपि भवति, यथा अव्ययी भावसमासः। अस्तु, तत्सर्वं कदाचित् भवन्तः विस्तरेण ज्ञास्यन्ति अथवा ये जानन्ति ते अवगच्छन्तः स्युः। अत्र अहं कमंशं वदन्नस्मि। अस्तु, अतिरिक्तः अगाधः डीप्ली अथवा सद्यः एषः व्याकरणांशः मया नावगतः इति यदि भवद्भिः अनुभूयेत त्यक्तुं शक्यते, चिन्ता नास्ति। श्लोकस्य सामान्यः अर्थः अपि यदि ज्ञातः सोऽपि पर्याप्तः भवति। तर्हि स्वः इति अव्ययम् अस्ति। समीचीनं। कः अर्थः? स्वर्गः इत्येव अर्थः अस्ति। स्वर्गः, स्वरव्ययं स्वर्गनाक, अत्र तु एवमस्ति वस्तुतः। स्वर्ग एकमेव पदमस्ति यत् स्वर्गनाक। स्वर्गः स्वर्गनाक त्रिदिव त्रिदशालयाः इति समस्तपदम् अस्ति। स्वर्गश्च, नाकश्च, त्रिदिवश्च, त्रिदशालयश्च, स्वर्गनाक त्रिदिव त्रिदशालयाः। एवं समासेषु इतरेतरयोगद्वन्द्वसमासः अत्र वर्तते। एते शब्दाः पुल्लिङ्गे भवन्ति। रूपभेदेन एतेषां पुल्लिङ्गनिर्णयः कर्तव्यः। आलयशब्दः अपि पुल्लिङ्गे भवति, किञ्च रामाः इतिवत् एतत् समग्रमपि समस्तपदं पुल्लिङ्गे अस्ति इति कारणतः पुल्लिङ्गनिश्चयः अत्र करणीयः। ततः सुरलोकः इति
अपि च अत्र अत्र एतदपि समस्तपदमस्ति। द्यो दिवौ द्यो दिवौ द्वे स्त्रियां। तत्र द्यो अ, इति मूलशब्दः भवति, अस्य पदं निर्मितं भवति द्यौः इति। अ, सुरलोकः इति एकः शब्दः अकारान्तः अस्ति, सः किञ्च द्यो। द्यो शब्दः गोशब्दवत् भवति, अत्र व्युत्पत्तिविचारः अपि करिष्यते। द्यौः इति भवति। तद्वत् दिवौ, दिवशब्दस्यापि प्रथमविभक्तेः एकवचने द्यौः इति रूपं भवति। अन्येषु रूपेषु कः व्यत्यासः तदपि वयं चिन्तयिष्यामः। नाम सुरलोकः इति एकः शब्दः पुल्लिङ्गे, द्यो दिवौ एतत् शब्दद्वयं स्त्रियां भवति। द्वे स्त्रियां नाम एते द्वे स्त्रीलिङ्गे भवतः। द्यौ द्यो इति शब्दः, दिव इति शब्दः अपि स्त्रीलिङ्गे भवति। स्त्रीलिङ्गे अस्य रूपाणि भवन्ति। अर्थः तु स्वर्गः एव, अर्थो न भिद्यते, अर्थः तु स्वर्गः एव भवति। क्लीबे त्रिविष्टपम्, अपि च त्रिविष्टप इति कश्चन शब्दः वर्तते, सः तु क्लीबलिङ्गे भवति। विशेषतः अत्र लिङ्गनिर्देशः कृतः अस्ति, नाम नपुंसकलिङ्गे एव त्रिविष्टप इति शब्दः भवति इति भावः। तत्र एतस्मिन् श्लोके स्वर्गस्य पर्यायशब्दाः ये उक्ताः, तेषां कथं व्युत्पत्तिः सम्भवति इति एकमेकं वयं क्रमशः पश्यामः। इदानीम् अत्र बहुविधरीत्या भवताम् अपेक्षाः भवितुमर्हन्ति। यथा महोदय, एतावदेव पर्याप्तम् अस्ति, मया यावद् अवगन्तव्यमासीत् तावद् अवगतं। किं नाम, अस्मिन् श्लोके स्वर्गशब्दस्य पर्यायशब्दाः सन्ति। स्वः, स्वर्गः, नाकः, त्रिदिवः, त्रिदशालयः, सुरलोकः, द्यौः द्यौः, हा? त्रिविष्टपम्, एते शब्दाः स्वर्गस्य पर्यायशब्दाः सन्ति। वाङ्मये एतेषु शब्देषु यदि क्वापि कश्चन शब्दः दृश्येत, वाङ्मये नाम संस्कृतवाङ्मये, तदा अहम् अवगमिष्यामि, आम्, तत्र त्रिविष्टपशब्दः, आम्, स्वर्गः, अस्य अर्थः स्वर्गः इति अस्ति। एतावदपि यदि भवन्तः बुद्धौ स्थापयन्ति तर्हि पर्याप्तं भवति। परन्तु इदानीं स्वर्गार्थे स्वः इति शब्दः कथं, नाम कथं तस्मात् शब्दात् स्वर्गार्थः आयाति? स्वर्गशब्दः प्रसिद्धशब्दः अस्ति, वस्तुतः स्वर्गशब्दस्यापि कः अर्थः एतत्तु वयं जानीमः खलु। भवन्तः कदाचित् स्वमातृभाषायां श्रुतवन्तः स्युः, ओह, स्वर्गः नाम यत्र सुखं भवति, आनन्दः भवति, चिदा तत्र सच्चिदानन्द तत्र सुखं भवति। हम्म? तादृशः कश्चन लोकविशेषः स्वर्गः भवति इति तु भवन्तः श्रुतवन्तः स्युः। परन्तु स्वर्गशब्दात् तादृशः अर्थः अ, कथम् आयाति? अथवा एते सर्वेपि शब्दाः ये सन्ति, नाक, त्रिदिव, त्रिदशालय, त्रिदिव इति, अस्मात् स्वर्गार्थः कथम् आयाति? त्रिदशालय कोऽर्थः? स्वर्गशब्दः कथम् इतः आयाति इति यदि अस्माभिः ज्ञातव्यं, तर्हि किञ्चित् अस्माभिः तत्र व्याकरणवासना ग्राह्या भवति, आघ्राह्य, तत्र आघ्रेया भवति। अर्थात् व्याकरणगन्धः अपेक्षितः भवति। अहं बहु अत्र अगाधरूपेण तु व्याकरणांशं न वदिष्यामि, सामान्यतया वदिष्यामि। पाठान्ते भवतां प्रश्नाः यदि स्युः तर्हि यथा सामर्थ्यं यथा मति च तत्र समाधानानि वक्तुं प्रयतिष्ये। तत्र स्वः इति अस्ति खलु। स्वः अस्मिन् विषये व्युत्पत्तिस्वीकारे तत्र अ, मतभेदाः भवन्ति। नाम मतभेदाः नाम एकस्य शब्दस्य वयं बहुप्रकारेण व्युत्पत्तिं प्रदर्शयितुं शक्नुमः। तत्र केचन कथयन्ति स्वर्यते, स्तूयते, स्वर्यते अर्थात् स्तूयते इति स्वर्गः। ते अत्र क्षन्तव्य विलिख्य दर्शयामि। ते अत्र
सृ इति धातुं स्वीकुर्वन्ति। सृ इति धातुः वस्तुतः शब्दार्थे भवति, अपि च उपतापार्थे अपि भवति, परन्तु धातूनाम् अनेके अर्थाः भवन्ति। ततः नाम यः स्वर्यते, नाम यः स्तूयते, नाम यस्य स्तुतिः क्रियते इत्यस्मिन् अर्थे केचन अत्र विच् इति प्रत्ययं कथयन्ति। अन्येभ्योऽपि दृश्यन्ते इति सूत्रेण विच् प्रत्ययः सर्वलोपी भवति। अत्र चकारस्य इति संज्ञा भवति, इकारस्यापि लोपः भवति, उवकारः अवशिष्यते, तस्यापि एकेन पाणिनिसूत्रेण वेरप्रत्ययस्य इत्याख्येन लोपः भवति, किमपि न अवशिष्यते, सर्वोऽपि प्रत्ययः लुप्यते, परन्तु तस्य अर्थस्तु तत्र उपस्थितः भवति। ततः अत्र सार्वधातुकारधातुकयोः इति एकं सूत्रमस्ति, तेन ऋ वर्णस्य स्थाने अर् इति गुणं कुर्वन्ति उरण्डपरः इति सूत्रस्य साहाय्येन। ततः अत्र रेफस्य खरवसानयोर्विसर्जनीयः इत्यनेन सूत्रेण विसर्गादेशं कुर्वन्ति, स्वः इति रूपं साधयन्ति। एवं रीत्या नाम स्वर्गलोकः तादृशः भवति यस्य सर्वदा स्तुतिः क्रियते। भोः तादृशानि उत्तमानि कर्माणि करणीयानि येन स्वर्गः प्राप्येत। स्वर्गे सर्वविधः आनन्दः अस्ति, मोक्षावस्था भवति, तत्र दुःखं न भवति, क्लेशः न भवति, स्वर्गप्राप्तिः करणीया इति कृत्वा तस्य स्तुतिं कुर्वन्ति। अतः एषः स्वः इति भवति। परन्तु तदेव स्वः इति अस्ति, परन्तु एतत् अव्ययं भवति। कुतः नाम कः शब्दः अव्ययं भवेत्, कः शब्दः अव्ययं न भवेत् इति वस्तुतः कोशं दृष्ट्वा तु वयं जानीमः, परन्तु कोशं दृष्ट्वा वयं पश्चात् जानीमः। कोशः अपि यतः उत्पन्नः तत् भवति वस्तुतः व्याकरणशास्त्रं। समीचीनम्। अत एव अहम् उपोद्घातसमयेपि उक्तवान् आसम्, अमरसिंहः पापीयान् सर्वं भाष्यमचूचुरुत् इति। अमरसिंहमहोदयः समग्रमपि भाष्यं चोरितवान्। अतः यद्यपि तत् चाटुचणकमिव अस्ति, एतेन अमरकोशकारस्य निन्दा नास्ति, परन्तु तं प्रति तथा विद्वांसः तथा भावं स्थापयन्ति यत् अमरकोशकारः तु महापण्डितः, सर्वम् अपि व्याकरणं तस्य करतलगतम् आसीत्, सः महता श्रमेण व्याकरणं साधितवान् इति। तत्र मान्यः स्वरादिगणः एकः निर्मितः वर्तते, स्वरादिनिपातमव्ययम्। स्वरादिगणे केचन शब्दाः पठिताः वर्तन्ते, तत्र प्रथमः एव शब्दः स्वर् इति शब्दः भवति। अतः स्वरादिगणे ये शब्दाः पठिताः सूत्रकारेण पाणिनिना, किञ्च तत्र निपाताः च ये भवन्ति तेषाम् अव्ययसंज्ञा सूत्रकारेण उक्ता वर्तते। अस्तु, अव्ययलक्षणम् उक्तमेव। यन्नव्येति तदव्ययं, नाम समानरूपेण यत् तिष्ठति तदव्ययं भवति। कदाचित् तत्र एवं भ्रमं न प्राप्नुवन्तु यत् अव्ययशब्दः अपि स्वर्गवाचकः अस्ति, तथा न। एतत् स्वर् इति शब्दस्य का जातिः, कीदृशः सः शब्दः इति निर्देशः अत्र कृतः वर्तते। तावदेव मान्यः। इदानीं वयं स्वर्गशब्दविषये अपि चिन्तयामः। तत्र केचन अत्र व्युत्पत्तिं कथयन्ति। सुष्ठु अर्ज्यते इति स्वर्गः इति। नाम सुष्ठु एतस्मिन् अर्थे सु इति उपसर्गः स्वीक्रियते, अपि च तत्र एकः धातुः एव अस्ति, अर्ज अर्जने। अर्ज इति धातुः अर्जनार्थकः वर्तते। ततः अत्र घञ् प्रत्ययं कुर्वन्ति, अकर्तरिचकारके संज्ञायाम् इत्यनेन सूत्रेण घञ् प्रत्ययः क्रियते। सुष्ठु अर्ज्यते इति स्वर्गः इत्येतस्मिन् अर्थे नाम सम्यक्तया शोभनप्रकारेण सुष्ठुतया यस्य अर्जनं भवति, स्वर्गस्य अर्जनम् एवं न भवति। उत्तमानि कर्माणि करणीयानि भवन्ति, पुण्यकर्माणि करणीयानि भवन्ति, दानदया करुणा परोपकारादीनि कर्माणि करणीयानि भवन्ति, तदा एवं सुष्ठुरीत्या सम्यक्तया जीवनाचरणं विधाय ततः परं स्वर्गः लभ्यते। घञ प्रत्ययस्य च अवशिष्यते, इति।
ततः अत्र कुत्वं भवति नाम चजोः कुघण्यत्वेन ज एतस्य ग इति भवति यणसन्धिः भवति सु अ इत्यनयोः सु इत्यत्र यः उकारः अस्ति तस्य तत्र इको यणचित्तेन व भवति तर्हि अ, स्व अर्ग अ इति मेलयन्ति तदा विभक्तिकार्यं कुर्वन्ति स्वर्गः इति रूपं सिद्धं भवति एवं रीत्या व्युत्पत्तिम् अत्र वयं स्वीकर्तुं शक्नुमः अपि च वस्तुतः व्युत्पत्तिः अपि बहुविधरीत्या भवितुम् अर्हति एकस्य एव शब्दस्य वयं व्याकरणदृष्ट्या अनेकविधां व्युत्पत्तिं कथयितुं शक्नुमः परन्तु अत्र अहं सामान्येन एकामेकां व्युत्पत्तिं वदन् अग्रे गमिष्यामि मान्यः स्वर्गः इति सिद्धम् इदानीम् अग्रे पश्यन्तु नाकः इति अस्ति सम्यक् इदं नाक एतस्य सम्यक्तया व्युत्पत्तिः यदि अस्माभिः अर्थः अपि यदि अस्माभिः ज्ञातव्यः तर्हि तत्र क शब्दस्य आदौ अर्थः ज्ञातव्यः क इति क हम्म। क शब्दस्य अर्थः भवति मान्याः कम कम इति मूलतः शब्दः क पदं भवति कम भवति सुखम सुखम इति सम्यक् न सुखम न कम अकम सम्यक् नञ इत्यनेन सह समासः क्रियते कम एतस्य कम अर्थात् सुखम तदपि अग्रे वयं पठिष्यामः न कम अकम नाम सुखस्य विपरीतं तर्हि सुखस्य विपरीतं किं भवति सुखस्य विपरीतं भवति दुःखं सम्यक् दुःखं यत्र भवति वस्तुतः तत्तु नरकतुल्यं भवति अथवा नरकमेव भवति तर्हि न भवति अकं यत्र न भवति अकं यत्र तत् भवति नाकं नाकम् इति भवति सम्यक् अतः क्षन्तव्य न भवति न अकं यत्र सः भवति नाकः इति पुल्लिङ्गे अस्ति खलु एषः शब्दः सत्यम् अकम् इति तु न कम् इति तु नपुंसकलिङ्गे अर्थात् सुखं न सुखम् अकं हम्म, न भवति अकं यत्र तादृशस्थानविशेषः नाकः इत्युच्यते अर्थात् स्वर्गः इत्युच्यते सम्यक् अतः नाकशब्दः कथं स्वर्गार्थं भजते एवं वयं क्रमशः व्युत्पत्तिं दृष्ट्वा ज्ञातुं शक्नुमः मान्यः अत्र यद्यपि नया समासः भवति नया समासः यदि भवति तर्हि वस्तुतः अत्र एकं सूत्रं भवति नलोपो नयः नलोपो नयः इत्यनेन सूत्रेण यद्यपि नकारस्य लोपः स्यात् यथा तद्भवति खलु अ न ब्राह्मणः अब्राह्मणः इत्यादीनि उदाहरणानि साध्यन्ते खलु तद्वद् न अकम् इति अवस्थायां वस्तुतः अत्र किं स्यात् इति चेत् किञ्चित् विशेषं वदामि न अकम् इति अवस्थायां कार्यद्वयं स्यात् एकं तु न इत्यत्र विद्यमानः यः नै अस्ति तस्य लोपः स्यात् अवशिष्येत न अकं ततः तस्मान् नुडचि इत्यनेन नुडागमः स्यात् अन् अकम् अनकं किं स्यात् अनकं परन्तु अनकम् इति अनिष्टं रूपं भवति एवं रीत्या न भवति अत्र नलोपः न स्यात् एतदर्थं तत्र एकं सूत्रं पठ्यते मया अधुनैव दर्श्यमानः आसीत् हा अत्र पश्यन्तु न भ्राण् न वेदानासत्या नमुचि नकुल नख नपुंसक नक्षत्र नक्र नाकेषु प्रकृति नाकशब्दः अत्रापि सूत्रकारेण पठितः वर्तते नाम एतेषु शब्देषु न भ्राट् न पात् न वेद इत्यादि इत्यादि नाकशब्दः येषु शब्देषु यः नै भवति खलु तस्य यः नकारः भवति खलु तस्य लोपः न भवति सः नकारः तथैव तिष्ठति अतः
न अकम् इत्यवस्थायाम् अकस्सवर्णदीर्घः इत्यनेन सवर्णदीर्घः भवति। नाक इति रूपं सिद्धं भवति। नाकः स्वर्गार्थे इदं सिद्धं भवति मान्यः। इदानीं वयम् अग्रिमं शब्दमत्र विचारयिष्यामः। अग्रिमः शब्दः तावत् त्रिदिवः इति भवति। पश्यन्तु, त्रिदिवः इति सम्यक् अत्र आ, तिस्रः अवस्थाः भवन्ति। अ, ताः अवस्थाः नाम वयसः तिस्रः अवस्थाः प्रसिद्धाः सन्ति खलु। एका अवस्था अस्ति तत्र बाल्यावस्था सामान्यतया, द्वितीया यौवनावस्था, तृतीया वृद्धावस्था। अतः तत्र त्रिषु अपि अवस्थासु अत्र दीव्यन्ति। अत्र नाम तादृशस्थाने, तादृशस्थानमत्र त्रिदिवः इति पदवाच्यः भवति मान्यः। सम्यक् अत्र तदेव विग्रहः यथा मया उक्तः एव। तत्र एकक्षणं त्रि उपपदपूर्वकात् तत्र दिव् इति धातोः कप् प्रत्ययः भवति। सम्यक् कप् प्रत्ययस्य अ अवशिष्यते। ततः मेलनेन त्रिदिवः इति रूपं तत्र सिद्धं भवति। नाम अस्य पदस्य अभिप्रायः एषः एव अस्ति। दिव दिव इत्यत्र दिवु धातुः भवति। दिवुक्रीडा विजिगीषा इत्यादिषु अर्थेषु भवति। नाम तिस्रः याः अवस्थाः भवन्ति, सम्यक् तासु अवस्थासु अपि जातासु अपि सर्वदा अत्र दीव्यन्ति नाम प्रकाशन्ते। नाम तत्र तेषां तत्र अवस्था प्रभावः न भवति। अस्माकम् अस्मिन् मृत्युलोके भुवि लोके तिस्रः अवस्था भवन्ति। भिन्नभिन्नरीत्या तासाम् अवस्थानां प्रवर्तनं भवति। तथा न अत्र तु तिस्रः अपि अवस्थाः सन्ति। यदि तर्हि तिसृषु अपि अवस्थासु अत्र जनाः दीव्यन्ति इति इत्यपि केचन कथयन्ति। अपि च केचन एवं वदन्ति, व्युत्पत्तिम् एवमपि अत्र प्रकटयन्ति यत् त्रयः दीव्यन्ति यत्र सः अपि त्रिदिवः भवति। तर्हि ते त्रयः कः? तर्हि तत्र भानुजीदीक्षितमहोदयः रामाश्रमी व्याख्यायां कथयति, त्रयः ब्रह्म विष्णु रुद्राः दीव्यन्ति यत्र सः अपि स्वर्गः भवति। ब्रह्म सः ईश्वरः, यः सृष्टिं तत्र पालयति। विष्णुः उत्पादकः, संहारकः शिवः। एकस्य एव ईश्वरस्य एतानि नामानि भवन्ति। यतः वैदिकः ईश्वरवादः नाम एकेश्वरवादः भवति। अतः तादृशः सः ब्रह्मविष्णुरुद्रस्वरूपः ईश्वरः यत्र दीव्यति प्रकाशते, नाम यद्यपि ईश्वरः तु सर्वत्र अस्ति, परन्तु स्वर्गलोके नाम विशेषेण तस्य अनुभूतिः भवति। सम्यक् वस्तुतः एतदपि अत्र कथयितुम् इच्छामि। स्वर्गलोकः कुत्रचित् पृथक्तया निर्मितः अस्ति इति नास्ति। यत्र देवराज इन्द्रः उपविशति, शासनं करोति, देवलोकः सः इति वस्तुतः वेदान्तदृष्ट्या पश्यामः तथा नास्ति। वस्तुतः सर्वविधः आनन्दः, आत्मानन्दः, आत्मनः तोषः, सन्तोषः, क्लेशः, चित्तरागः, द्वेषः यत्र न भवति, सः कालः, सः समयः, तत् स्थानं स्वर्गः इत्येव। अतः यदि परमात्मतत्त्वेन कस्यचित् साक्षात्कारः जायते, सः परमात्मतत्त्वस्य आनन्दम् अनुभवति, तर्हि तत्र सः कुत्रापि स्वर्गस्य अनुभूतिं करोति एव। अतः तादृशी अपि अत्र काचित् दृष्टिः स्थाप्यते विज्ञैः। अग्रे पश्यन्तु मान्याः, त्रिदशालयाः इति अस्ति। सम्यक् तर्हि
त्रिदशानाम् आलयः त्रिदशालयः इत्युच्यते। सम्यक्। आलयः नाम भुवनविशेषः, स्थानविशेषः। सम्यक्। तर्हि त्रिदशाः के, वयम् अग्रिमे एव श्लोके पठिष्यामः। त्रिदशशब्दः देववाचकः भवति। देवतायाः अग्रिमश्लोकत्रयेण वयं षड्विंशतिं नामानि पठिष्यामः। सप्तमे अष्टमे नवमे च श्लोके षड्विंशतिं नामानि देवतानां पठिष्यामः, पर्यायशब्दान् पठिष्यामः। तेषु एकः शब्दः त्रिदशशब्दः अपि भविष्यति, आगमिष्यति। त्रिदशः नाम देवः इत्यर्थः भवति। तर्हि तत्र त्रिदशः इत्यस्य कोऽर्थः इति चेत्, त्रिशब्देन अत्र तृतीया इत्यर्थः ग्राह्यः। तृतीया यौवनाख्या दशा येषां ते त्रिदिवाः भवन्ति मान्यः। तत्र तृतीया यौवनाख्या दशा, दशा नाम अवस्था। एका अवस्था शैशवावस्था अथवा बाल्यावस्था, द्वितीयावस्था कुमारावस्था, तृतीयावस्था यौवनावस्था। अवस्थानां भेदपरिगणने अपि भेदाः सन्ति। केचन मुख्यतया तिस्रः एव अवस्थाः स्वीकुर्वन्ति, यथा बाल्यं यौवनं वार्धक्यं। केचन तु शैशवावस्था, वस्तुतः तथा भवति अपि। शैशवावस्था अस्ति, बाल्यावस्था अस्ति, किशोरावस्था अस्ति, कुमारावस्था अस्ति, तदनन्तरं यौवनावस्था अस्ति, अनन्तरं वृद्धावस्था, एवं रीत्या अपि केचन कथयन्ति। परन्तु प्रसिद्धिं पश्यामश्चेत् तर्हि शैशवः, बाल्यं यौवनं च इति यदि विभागं कुर्मः, केचन बाल्यकुमारावस्थयोः एकत्रैव अन्तर्भावं कुर्वन्ति। तर्हि तत्र तृतीया यौवनाख्या दशा एव भवति येषां। क्षन्तव्यं, मया एतद् करणीयम् अत्र हैलैट्। तृतीया यौवनाख्या एव दशा नाम अवस्था भवति यत्र सर्वदा तत्र बाल्यं शैशवं वा नास्ति, वृद्धावस्था नास्ति, ते युवानः एव भवन्ति। वस्तुतः एतादृश यौवनाख्य दशया अपि पारमार्थिकदृष्ट्या अत्र तृतीया यौवनाख्या दशा या उक्ता वर्तते, तस्याः अपि अत्र विविधः अर्थः गृहीतुं शक्यः। पश्यन्तु, यदा कश्चन मुमुक्षुः मोक्षं यः प्राप्तुम् इच्छति, परमात्मनः मार्गे अग्रे गन्तुम् उद्युक्तः भवति, तदा तस्य शरीरं जीर्णं जायते चेदपि तस्य हृदयं, तस्य आत्मा अथवा आत्मनः सः उत्साहः सर्वदापि युवा एव भवति। ओह, अहं तु परमानन्द सहोदरः अस्मि, परमानन्दः मयि विलसति, अहं तादृशे अलौकिके विलक्षणे आनन्दे अस्मि। तस्य आनन्दस्य क्षीणता न भवति कदापि। सः लौकिक दुःखैः पीडितः अस्ति चेदपि तेन परमानन्देन सह सर्वदा अपि सन्तुष्टः तुष्टश्च भवति। सम्यक्। अतः तादृशस्य भावविशेषस्य अन्तः सर्वदा युवत्वं तिष्ठति, यौवनं तिष्ठति। सा च तृतीया अवस्था भवति यत्र ते भवन्ति, तादृशाः उच्यन्ते त्रिदशाः। त्रिदशा अर्थात् देवाः। तादृशदेवानाम् आलयः भवति त्रिदशालयः। त्रिदशालयः नाम स्वर्गः इति। समीचीनम्। एतत्तु नाम सामान्यतया अत्र तत्र त्रिदश शब्दविषये मया अत्र उक्तं। वस्तुतः तत्र आलयशब्दः अपि अत्र व्युत्पादितुं शक्यते। तदेव आलीयते अस्मिन् इति, आलयः इति भवति आम् उपसर्गपूर्वकात् ली धातोः तत्र अच् प्रत्ययः भवति, गृहम् इति तस्य अर्थः भवति। अतः त्रिदशानाम् आलयः त्रिदशालयः भवति इति अत्र अवगन्तव्यः। नाम किमर्थं त्रिदशालयशब्दः स्वर्गार्थे प्रयुक्तः इति अस्माकं बोधः पूर्णतया तदैव ज्ञायते, तदैव जायते यदा वयं व्याकरणव्युत्पत्तिदृष्ट्या तत्र विचारं कुर्मः। अग्रे पश्यामः। सुरलोकः इत्यस्ति। समीचीनं। तत्र सुराणां लोकः सुरलोकः। सुराश्च के? सुराः भवन्ति देवाः इति उच्यते। सुरशब्दस्यापि व्युत्पत्तिं वयम् अग्रे पठिष्यामः एव। अग्रे सुरशब्दः आगमिष्यति।
सुष्ठु राति अर्थात ददाति अस्माकम् अभीष्टं यः सः सुरः भवति। अथवा सम्यक्तया सुरति, सुरधातुरपि अस्ति, सुरति अर्थात शोभते यः सः सुरः भवति। अपि च सुराणां लोकः, लोकः नाम तत्र प्रपञ्चविशेषः भुवनं। तत्र लोकधातोः घञ् प्रत्ययं कृत्वा लोकशब्दः सिद्धः भवति, लोकृ इति धातुरेव अस्ति। अतः सुरलोक, सुराणां लोकः सुरलोकः भवति इति। अग्रे पश्यन्तु मान्याः, द्वौ शब्दौ स्तः। द्यो इति एकः शब्दः अस्ति, दिवौ इति एकः शब्दः अस्ति। अनयोः व्युत्पत्तिम् अहं पश्चात् कथयिष्यामि, परन्तु उभयोः शब्दयोः किञ्चित् भेदम् अहं भवतां कृते ज्ञापयितुम् इच्छामि। पश्यन्तु, अत्र एकक्षणं। तत्र गोशब्दः भवद्भिः श्रुतः स्यात्, ओकारान्तः। तद्वत् एषः अपि शब्दः भवति। एकक्षणं वदामि। धातुपाठः, शब्दपाठः, शब्दपाठः, शब्दद्वयमपि उद्घाट्य स्थापयामि, भवतां स्पष्टता भविष्यति। इदानीं पश्यन्तु, द्यो शब्दः अस्ति। अस्य सर्वाणि अपि रूपाणि गो शब्दवत् भवन्ति। यथा गौ गावौ गावः, तद्वत् द्यौः द्यावौ द्यावः एवम्। अर्थः कः? स्वर्गः इत्येव। एवमेव एकः शब्दः भवति दिव् इति। अत्र पश्यन्तु, दिव् वकारान्त स्त्रीलिङ्गः। अस्य रूपेषु भेदः भवति मान्यः। प्रथमपुरुष एकवचने तु समानता भवति, द्यौः नाम यथा ओकारान्तस्य द्यो शब्दस्य रूपाणि तद्वद् एव। परन्तु अग्रे भेदाः भवन्ति। मूलशब्दः तु अत्र दिव इत्येव भवति। दिव औत् इत्यनेन सूत्रेण वकारस्य औ इति आदेशः भवति, ततः यणसन्धिः भवति, द्यौ इति सिद्धं भवति एकवचने। द्विवचने तु दिवौ दिवः दिवं दिवौ दिवः, एवं रीत्या रूपभेदः भवति। अर्थः उभयोः समानः। प्रथमा विभक्तेः एकवचने चापि रूपं समानम् अस्ति, सम्बोधने अपि एकवचने समानम् अस्ति, अन्यत्र भेदः भवति मान्यः। अत्र भवन्तः पश्यन्तः एव सन्ति, द्यौः द्यावौ द्यावः, द्यां द्यावौ द्याः इत्याद्यवं रूपाणि भवन्ति, परन्तु अत्र तु तावत् भेदः अस्ति एव। सम्यक्। अस्तु, इदानीम् अत्र प्रकृतम् आगच्छामि। तत्र भवन्तः पश्यन्ति चेत् क्षन्तव्यम्। द्यो शब्दे तत्र द्योतन्ते अस्याम् इति द्युत धातुं स्वीकुर्वन्ति। द्युत्, द्युत दीप्तौ, दीप्त्यर्थकः वर्तते, नाम ग्लो, शैनिङ्ग् इति अर्थः भवति खलु। द्योतन्ते अस्याम् इति द्यौः। अत्र द्युत इति धातोः तत्र बाहुलकात् डो प्रत्ययं वदन्ति। तत्र उणादयो बहुलम् इति अस्ति एव, डो इति प्रत्ययः। कः प्रत्ययः? डो। एषः डित् अस्ति। डकारस्य इति संज्ञा भवति ओ इति अवशिष्यते। ततः डित् सामर्थ्यात् टेः इत्यस्य सूत्रस्य प्रवृत्त्या द्युत् इत्यत्र यः टिभागः अस्ति, कः? उत्, तस्य लोपः भवति। किम् अवशिष्यते? द्य ओ। सम्यक्। मेलनेन किं जायते? द्यो इति शब्दः सिद्धः भवति। तस्य मया अन्यानि रूपाणि भवतां पुरतः दर्शितानि वा? सम्यक्। आम्। ततः दिव् शब्दस्य अपि निर्माणं कुर्वन्ति, दिव् इति। तत्र तत्र विग्रहः किञ्चित् भिद्यते। द्यो शब्दस्य कः विग्रहः दृष्टः अस्माभिः? द्योतन्ते अस्याम् इति द्यौः। दिव् शब्दस्य विग्रहः अत्र भविष्यति दीव्यन्ति अस्याम्। सम्यक्। एवम् एतादृशविग्रहे अत्र क्विप् इति प्रत्ययं वदन्ति। दीव्यन्ति, अस्य सर्वलोपः भवति। किम् अवशिष्यते? दिव अवशिष्यते। कृतद्धितसमासाश्च इत्यनेन अस्य प्रातिपदिकसंज्ञा भवति। तर्हि पश्यन्तु, धातुः प्रातिपदिकरूपेण लब्धः भवति। दिवादिगणस्य प्रथमः धातुः भवति एषः पाणिनीयव्याकरणे। अतः एषः कस्यचन प्रत्ययस्य साहाय्येन एषः धातुः तत्र प्रातिपदिकरूपं गृह्णाति। ततः द्यौः, दिवौ, दिवः इत्यादीनि रूपाणि भवन्ति। सुप्रत्यये परतः दिव औत् इत्यनेन सूत्रेण वकारस्य स्थाने औ भवति। ततः यणसन्धिः भवति, गुणः क्रियते।
गुणादिकं क्षन्तव्यं यण क्रियते ततः अत्र द्यौः इति रूपं सिद्धं भवति सम्यक् एवं रीत्या अत्र व्युत्पत्त्या लभ्यते अर्थविशेषः सम्यक् हा ततः अनन्तरं हा एतत् शब्दद्वयं स्त्रीलिङ्गे भवति ततः उक्तं क्लीबे त्रिविष्टपम् इति उच्यते हा, तर्हि प्रकृते अ, अस्य विग्रहः उच्यते हा त्रिविष्टपम् इति अस्ति खलु सम्यक् हम्म। तर्हि हा, तृतीयम् अस्य विग्रहः कथं तत्र व्याख्यात्रा उक्तः वर्तते तृतीयं विष्टपं त्रिविष्टपम् इति उच्यते आ, तत्र विष्टपशब्दः विष्टप आदिसेवनमृत्यः एकक्षणं वदामि समीचीनम् आदौ अत्र विष्टपशब्दस्य व्युत्पत्तिं कथयन्ति विष्टप इति ततः परतः तृतीयं विष्टपम् इत्यपि प्रतिपादयन्ति परन्तु अत्र एकक्षणम् ठीक है अस्तु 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 हा, मान्यः हा, विष्टप शब्दे शब्दस्य विषये एकवारं विचारं कृत्वा ततः परं वयं प्रश्नान् स्वीकरिष्यामः अद्यतनकक्षां च उपसंहरिष्यामः हा, विशन्ति अस्मिन् सुकृतनः सुकृतिनः एवं तत्र व्याख्यात्र उच्यते विशन्ति अर्थात् प्रविशन्ति सुकृतिनः सुकृतिनः नाम येषां कर्माणि उत्तमानि भवन्ति ये सम्यक्तया उत्तमानि कर्माणि कृतवन्तः भवन्ति हा तर्हि तत्र वि इति उपसर्गपूर्वकात् नैव वि उपसर्गः नास्ति विश् इति धातोः तत्र कप् प्रत्ययः क्रियते क इति इगुपधः ज्ञाप्रीकिरः कः इगुपधः अस्ति खलु एषः धातुः अतः कप् प्रत्ययस्य अवशिष्यते तस्य एव च प्रकृते बाहुलकात् तुट् आगमः अपि क्रियते तस्य तु इति अवशिष्यते ततः व्रश्च भ्रश्च इत्यादि सूत्रद्वारा अस्य स्थाने ष इति भवति टुनाष्टु इत्यनेन तकारस्य टकारः अपि भवति एकक्षणम् तर्हि विष्ट विष्ट इति आगतं खलु विष्टपं तृतीयः विष्टपः एकक्षणं विष्टप ततः एषः एषः वस्तुतः शब्दः निपात्यते अस्य उणादि प्रत्यय केचन विषधातोः अत्र कपन् प्रत्ययं वदन्ति एवं कपन् एकक्षणम् अस्मिन् विषये किञ्चित् वदामि विश् इति धातुः यदा स्वीकृतः विश् तदा उणादिप्रत्ययं कपन् इति प्रत्ययं कुर्वन्ति कपन् एतस्य ककारस्यापि तु संज्ञा भवति नकारस्यापि तु संज्ञा भवति किम् अवशिष्यते अप विश् अप अस्य च तुडागमः अपि भवति सम्यक् तदनन्तरं व्रश्च भ्रश्च इत्यादि सूत्रद्वारा अस्य ष्टुत्वं भवति क्षन्तव्य शकारस्य षत्वं भवति तदनन्तरं ष्टुनाष्टुः इत्यनेन अस्य तकारस्य टकारः भवति ततः विष्टप इति शब्दः सिद्धः भवति सम्यक् हा ततः अत्र व्युत्पाद्यते तृतीयं विष्टपं त्रिविष्टपम् अपि च विष्टपशब्दस्य कः अर्थः उक्तः विशन्ति अस्मिन् सुकृतनः नाम यस्मिन्
सुकृतिनः ये सन्ति ते प्रवेशं कुर्वन्ति, तद् भवति विष्टपम्। अपि च तृतीयं विष्टपं त्रिविष्टपम् इति उच्यते। सम्यक्। तृतीय इति पूर्णार्थकः अर्थः त्रिशब्देन अत्र स्वीक्रियते। कुत्र? अत्र पश्यन्तु, त्रिविष्टप इति शब्दे। सम्यक्। तर्हि तृतीयः लोकविशेषः, तत्र ये प्रविशन्ति तादृशः लोकः त्रिविष्टप इत्युच्यते। यथा अधः पाताललोकः अस्ति, एषः भूमिलोकः अस्ति, भूमिलोकात् ऊर्ध्वं गत्वा एकः द्युलोकः, दिवलोकः इति कल्प्यते खलु। एवं लोक गणनामपि केचन कुर्वन्ति। अतः एतादृशे तृतीये विशिष्टे लोके प्रवेशः भवति यत्र जनानां, तादृशः सः लोकविशेषः त्रिविष्टपपदवाच्यः भवति। त्रिविष्टपशब्देन व्यवह्रियते, सः स्वर्गः भवति इति। अस्तु मान्याः, इदानीं भवन्तः भवताम् अभिप्रायमपि कथयन्तु यत् एवं व्याकरणविशेषं भवन्तः श्रोतुम् इच्छन्ति अथवा न इच्छन्ति। यद्यपि नाम किम् एतत् बहु डीप्ली जायते वा, अथवा सामान्यम् अर्थम् एव भवन्तः श्रुत्वा अग्रे गन्तुम् इच्छन्ति, अथवा एतत् बोरिङ्ग् सर्वं भवति इति कृपया वदन्तु। आं महोदय, व्याकरणमपि इच्छामः, एवं सम्यक् भवति। एवं महोदय। अपि च एवं रीत्या भवतां तत्र नाम उत्तमं। भवत्यै धन्यवादः महोदय। अद्यतनपाठमादाय अपि केऽपि प्रश्नाः सन्ति चेत् अवश्यं पृच्छन्तु। तर्हि वयम् अद्यतनपाठं। महोदय, त्रिविष्टपं मध्ये आमां। त्रि अधिक विष्ट इति ता प्रत्ययः भवति। मकार कुत्र भवति महोदय? मकार नपुंसकलिङ्ग इति वा? तदेव त्रिविष्टपशब्दात् सुप्रत्ययं कुर्मः खलु, एवं रीत्या। ततः यथा ज्ञानम् इत्यत्र सुस्थाने अम् आदेशः भवति, पूर्वरूपं भवति, तदा त्रिविष्टपम् इति सिद्धं भवति। त्रिविष्टपम् इति त्रि सिद्धम्। इति संख्या भवति, ततः द्विगु समासः वा महोदय? नपुंसकलिङ्गे अत्र वस्तुतः अत्र द्विगुसमासः न भवति। तदेव अत्र वस्तुतः समाहारः भवति चेदेव द्विगुः भवति खलु? तदेव समाहारे द्विगुः भवति। वस्तुतः अत्र इत्थं व्युत्पादयन्ति यत् तृतीयं विष्टपं त्रिविष्टपम् इति वर्तते। त्रिशब्दः वस्तुतः अत्र पूर्णार्थकद्योतकः वर्तते। नाम यथा प्रथमः, द्वितीयः, तृतीयः, चतुर्थः, पञ्चमः, षष्ठः विशेषणभावत्वेन इमाः पूर्णसङ्ख्याः भवन्ति इमाः। अतः अत्र समाहारविवक्षा विग्रह द्वारा न दृश्यते। अतः द्विगुसमासम् अत्र न वक्तुं शक्नुमः इति भाति। अपि च त्रयाणां विष्टपानां समाहारः इति यदि केनापि विवक्षा क्रियते तदा तु अत्र द्विगुसमासं वक्तुं शक्नुमः, परन्तु त्रयाणां विष्टपानां समाहारः इति अत्र व्युत्पत्तिः न युज्यते। अतः कारणात् द्विगुसमासः अत्र स्वीकर्तुं द्विगुसमासं स्वीकर्तुम् अत्र क्लेशः अस्ति मान्यः। धन्यवादः महोदय। इतोपि एक विज्ञापनमस्ति। भवान् यद् वदति तदा सम्यक् ज्ञायते। सूत्रसहितं वदति किल, ततः सम्यक् ज्ञायते। किन्तु यदा वयं लिखामः तदा किञ्चित् कष्टं भवति महोदय। यद् भवान् पाठयति तद् एकवारं गणमध्ये प्रेषयितुं शक्यते वा? अस्तु, प्रिण्ट् औट् स्वीकृत्य अस्माकं हस्ते अपि भवति चेत्, स्थापयामः चेत् सुलभं भवति इति। धन्यवादः महोदय। यदि मम एवं शक्यता स्यात् अहम् अवश्यं करिष्यामि। अन्यथा अग्रिमपाठेषु किं करिष्यामि, सर्वमत्र विलिख्य एव दर्शयिष्यामि। भवान् विलिखति, किन्तु तत्र व्याख्यानं भवति किल महोदय, तद् न उपलभ्यते। ततः न भगिनी, अस्माकं पुनरभ्यासः भवति। यदि भवती श्रुत्वा एकवारं लिखति तत् समीचीनं भवति इति मम विश्वासः। ध्वनिमुद्रणम् अस्ति खलु भगिनी? ध्वनिमुद्रणं भवति। ध्वनिमुद्रणम् अस्ति, अतः तत्र एकवारं श्रुत्वा भवती एव यूट्यूब् मध्ये ध्वनिमुद्रणम् उत्तमम् उक्तं। भवती वंशी महोदय, पूर्णिमा महोदय अपि समाधानं सम्यक् उक्तम्। अपि च एकः विषयः, मया मम पक्षात् किमपि न उक्तम्। अहं तु अत्र एकः व्याख्याता अथवा विचारमानीय भवतां पुरतः स्थापयन् अस्मि। मया व्याख्यातः एव सर्वं स्वीकृतम् अस्ति। अत्र पश्यन्तु, यथा उदाहरणाय सुष्ठु अर्ज्यते स्वर्गः, कर्मणि घञ् प्रत्ययः अनेन सूत्रेण भवति।
इतः भवन्तः संख्यां दृष्ट्वा तत् सूत्रं प्रति अपि गन्तुं शक्नुवन्ति हलश्च एवं रीत्या किं भवति व्याख्यामध्ये बहवः कदाचित् खण्डनमण्डनपरकाः जटिलविषयाः अपि भवन्ति यथा एष उक्तवान् स्वरेते सुइति विच् इत्यादि सर्वम् उक्त्वा अनन्तरं कथयति तन्न नाम एवं नास्ति तदनन्तरं सः अन्ततः अत्र कन्क्लूजन् नाम तत्र साररूपेण अन्ततः कथयति यत् एषः शब्दः तु साक्षात् अव्युत्पन्नः अस्ति अपि च स्वरादिगणे एव पठनीयः स्वरादिगणे पाठात् एव अस्य अव्ययत्वं स्वीकरणीयं स्वरादिपाठात् अव्ययत्वम् एतदेव वदति आदौ अन्यैः याः याः व्युत्पत्तयः उक्ताः तासां खण्डनं करोति अथ अहं किं करोमि खण्डनमण्डनांशम् अहम् अत्र त्यजामि बहवः अत्र भाष्यस्थाः प्रौढविचाराः अपि सन्ति तान् अपि अहम् इतः त्यजामि भवतां सौकर्याय सारल्येन व्युत्पत्तेः अवगमनाय ये ये अंशाः अपेक्षिताः भवन्ति तान् अंशान् आनीय अहं भवतां पुरतः उपस्थापयामि तथापि अहं प्रयासं करिष्यामि अग्रिमे पाठेषु अहं स्क्रीन् मध्ये एव विलिख्य दर्शयेयम् अथवा तत्र बहुविधरीत्या व्याख्यासु अपि भवन्तः अन्वेषणं करिष्यन्ति चेत् लभ्यते अन्यथा अस्य पाठस्य वीडियो रिकार्ड् अपि भविष्यति एव भवन्तः एकवारं श्रुत्वा पुनः लिखन्ति नोट्स् कुर्वन्ति चेत् मयापि कोऽपि कथने दोषः आचरितः स्यात् तत् सोऽपि दोषः गृहीतः भविष्यति वयम् एवं रीत्या एतद् अग्रे नेतुं शक्ष्यामः मन्ये अस्तु यतोहि भवान् समयं नीत्वा तत्र सर्वेषां कृते वदन् अस्ति अतः अस्माकं गृहपाठं भवेत् अस्माभिः एकवारं तत् श्रुत्वा नोट्स् कुर्मः तत्र समीचीनं भवति इति मम विश्वासः आमां यदि तथा भवति तर्हि बहु उत्तमं मन्ये यतोहि तत् भवान् समयं नीत्वा तत् सर्वं विलिख्य दर्शयति तदेव उत्तमः कार्यम् अस्ति तत् ऊर्ध्वं किमपि न इच्छामः इति अपि अस्ति अस्माकं कृते धन्योऽस्मि मन्ये धन्योऽस्मि एकः प्रश्नः अस्ति महोदय तत्र द्यो दिवौ इति उक्तं तत्र प्रातिपदिकम् अस्ति अतः तत्र यदि प्रथमाविभक्त्यां शब्दः अस्ति तत्र द्यौः एव तत्र प्रयोगं कुर्मः किल तत्र यतोहि एषः समासः अस्ति खलु सत्यं प्रातिपदिकम् अस्ति अतः समासे यदि तत्र मूलप्रातिपदिकं स्वीक्रियते उत्पन्नस्य सुपः लुक् च भवति सत्यम् अतः तत्र वाक्येषु यदा प्रयोगं कुर्मः तर्हि तत्र द्यौः एव भवति तदा तु द्यौः इत्येव वक्तव्यं द्यौः क्षन्तव्यः तत्र द्यौः एव भवति तदा तु तथैव उक्तं समीचीनं तथास्ति बहु उत्तमम् अस्ति महोदय एतादृशः समीचीनम् अस्ति मम विश्वासः सर्वेषां कृते कथं भवति इति न जाने मम कृते तु बहु उत्तमः अस्ति धन्यवादः अस्तु महोदय भवत्याः सर्वदा स्वागतम् उत्तमम् अस्ति महोदय धन्यवादः धन्योऽस्मि सौम्य महोदय धन्योऽस्मि तर्हि धन्यवादः अन्ये केऽपि प्रश्नाः सन्ति भवान् शोधनं कृत्वा अस्माकं स्तरे किम् आवश्यकं तदेव वदति खलु तद् बहु उत्तमं महोदय धन्योऽस्मि महोदय धन्योऽस्मि सर्वेषां भवन्तः कालं दत्त्वा रविवासरेपि गृहकार्याणि त्यक्त्वा अत्र आयान्ति एतेन ममापि उत्साहः अस्ति आगामिवासरतः जूम् मध्ये एव भवति वा अग्रे अग्रे सर्वदा जूम् मध्ये एव भविष्यति यतोहि अत्र पूर्वं तु FCC इति एतदर्थम् आश्रितमासीत् कदाचित् समूहे संख्यां दृष्ट्वा भीतिः जाता ओह् अत्र तु 500 जनाः आगताः वर्तन्ते कथं जूम् मध्ये तु 100 जनाः एव भवन्ति परन्तु अधुना पश्यामश्चेत् अत्र 20 जनाः अपि क्लेशेन जायमानाः सन्ति अतः जूम् मध्ये परन्तु वयं तु निश्चयेन कुर्मः यतः बहवः तादृशाः अपि भवन्ति अहं जानामि येषां समये आनुकूल्यं न भवति देशे विदेशे अन्यत्र च ते तर्हि वीडियो रिकार्ड् शृण्वन्ति अतः निश्चयेन वयम् अत्र संख्याया प्रयोजनं नास्ति द्वित्राः जनाः अपि भविष्यन्ति वयं निश्चयेन करिष्यामः तथापि भवन्तः आगच्छन्ति चेत् सर्वदा स्वागतम् अस्ति ममपि उत्साहवर्धनं भवति निश्चयेन अग्रे कक्षां चालयिष्यामः सर्वेभ्यः नमस्कारः अस्तु धन्यवादः मङ्गलाचरणम् एकं कुर्मः नमस्कारः महोदय धन्यवादः महोदय ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च अस्तु मान्यः अग्रिमे तत्र रविवासरे पुनः मिलामः सर्वेभ्यः सप्रणामं धन्यवादाः उच्यन्ते
धन्यवादः महोदय। धन्यवादः। धन्यवादः धन्यवादः महोदय। नमो नमः।